मीनाक्षरमाम्नाय मन्दिरं योगेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनीय महावाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनीयसूत्रकारं च प्रणतोत्तमत्रयम्। ॐ नमः पाणिनिकाभ्याय पतञ्जलिभ्यः सत्यविद्या सम्प्रदाय कर्तृभ्यः नमो ऋषिभ्यो। पूर्वं या कारिका पठिता तस्यां कारिकायां विषयः कः अधीतः? दुर्यादीनां धातूनाम् अकथितं च इति एतेषां योगे अकथितं च इति सूत्रेण अपादानादीनाम् अविवक्षा भवति चेत् कर्मसंज्ञा भवति इति अधीतम्। तर्हि तत्र तस्मिन् प्रसङ्गे प्रधानकर्म अप्रधानकर्म इति विचारः कृतः। गान्धोद्धिपयः इत्यादिषु गवादयः अप्रधानकर्म नः वर्तन्ते इति अधीतम्। तदनन्तरम् अन्तर्भूतनिजर्थानां दुह्यादीनां निजन्तवत् सिद्धं पूर्वेण कर्मत्वं निजन्तं नियमस्तथा इति कारिका अधीता। तत्र विषयः कः? दुह्यादिषु दुहादयः ये धातवः सन्ति तेषु निजं विहाय अपि निष्प्रत्ययं विनापि तदर्थः यः अस्ति प्रेरणार्थः सः अर्थः केवल धातौ अपि भासते। अतः निजन्त अर्थात् प्रेरणार्थे कश्चन किञ्चित् कर्मसंज्ञकं भवति, सामान्य धात्वर्थे अन्यत् किञ्चित् कर्मसंज्ञकं भवति। उभयत्रापि कर्मसंज्ञा कर्तुरीप्सिततमं कर्म इति सूत्रेणैव भवति। अतः अकथितं च इति सूत्रमेव नापेक्षते इति अधीतम्। दुह इत्यस्य सर्वे श्रोतुं शक्नुवन्ति वा? शक्नुवन्ति वा सर्वे? पूर्वं किमधीतं? दुः इत्यादिषु धातुषु सः केवलधातुः नाम निच् रहितः एव धातुः। तथापि तत्र निचि यः अर्थः आयाति अर्थात् पाचि, गमि, वादि, पाठि एवं निजन्तेषु कश्चन अर्थः पठ, गम, वद एतेषु केवलधातुषु कश्चन अर्थः भवति इति उभयोः अर्थभेदः दृष्टः। सोदाहरणम् गम नाम गमनानुकूलव्यापारः, गमि इति निजन्तस्य गमनानुकूलव्यापारानुकूलव्यापारः इति अधीतम्। गमनानुकूलव्यापारे किञ्चित् कर्म, ग्राम इति कर्म। गमनानुकूलव्यापारानुकूलव्यापारे यं प्रेरयति, चैत्रं प्रेरयति मैत्रः इति चेत् चैत्रस्यापि कर्मसंज्ञा। उभयत्रापि कर्मसंज्ञा कर्तुरीप्सिततमं कर्म इति सूत्रेणैव सिद्धा। परन्तु गत्यादिषु अर्थेषु एव कर्मसंज्ञा भवेत् इति नियमार्थं गतिबुद्धिप्रत्यवसानार्थ इति सूत्रम् आरब्धम् इत्यपि अधीतम्। दुः इत्यादिषु धातुषु अपि एवं निचं विहाय अपि एतत् पूर्वं यद् दृष्टं तत्र निजन्ते व्यापारद्वयं तत्र कर्मद्वयं च लब्धम्। परन्तु दुहादिषु धातुषु किं भवति? निचं विहाय अपि व्यापारद्वयं भवति। अतः व्यापारद्वयात् जन्यं यत् फलं तदपि द्वयं भवति। तयोः फलयोः आश्रयत्वात् कर्म अपि द्वयं भवति। उभयत्रापि कर्मसंज्ञा कर्तुरीप्सिततमं कर्म इत्यनेनैव सिद्ध्यति। अतः अकथितं च इति सूत्रं नापेक्षते इति विचारः कृतः। एवं तर्हि कः क्लेशः? निजन्तेषु गत्यादिषु गत्यर्थकाः ये धातवः, गत्यर्थकाः, बुद्ध्यर्थकाः, प्रत्यवसानार्थकाः, शब्दकर्माणः, अकर्मकाः ये धातवः तेषु प्रयुक्तेषु एव निजन्तेषु एतेषु प्रयुक्तेषु एव कर्मसंज्ञा भवति
प्रयोज्यस्य इति नियमः कश्चन अधीतः खलु सः नियमः अत्रापि आगच्छेत् कुत्र दुहादिधातुप्रसङ्गेऽपि दुहादिधातवः गत्यर्थाः वा बुद्ध्यर्थाः वा प्रत्यवसानार्थकाः वा अकर्मकाः वा न सन्ति इति कृत्वा तेषां प्रयोगे वस्तुतः नियम आधारेण कर्मसंज्ञा कर्तुरीप्सिततमं कर्म इत्यनेन वा केनापि न सिद्ध्यति द्वयोः एकस्य तु कर्मसंज्ञा सिद्ध्यत्येव द्वयोः कर्मसंज्ञा न सम्भवति इति नियमात् तत्र कर्मसंज्ञा एव न स्यात् दुहादीनां धातूनां प्रयोगे इति चेत् तत्र अन्तिमायां पङ्क्तौ किमुक्तं निजन्तं नियमस्तथा सः नियमः यः उक्तः गत्याद्यर्थकाः धातवः निजन्ताः प्रयुक्ताश्चेत् एव कर्मसंज्ञा अन्ये धातवः निजन्ताः प्रयुक्ताश्चेत् तत्र प्रयोज्यस्य कर्मसंज्ञा न भवति इति नियमः केवलं निजन्तधातुप्रयोगविषये दुहादयः निजरहिताः व्यापारद्वयविशिष्टाः प्रयुज्यमानाः सन्ति इति कृत्वा सः नियमः दुहादिप्रसङ्गे न प्रवर्तते यदि एते पुनः निजन्ताः भवन्ति तर्हि सः विषयः भिन्नः निजरहिताः व्यापारद्वयसहिताः विशिष्टाः दुहादयः प्रयुज्यमानाः नियमस्तु निजन्ते नियमः कृतः निजरहितत्वात् सः नियमः अत्र न प्रवर्तते इति पूर्वस्यां कारिकायाम् अधीतम् एतावान् विषयः सर्वैः अवगतः अनन्तरम् अन्या या कारिका अस्ति तस्याः कारिकायाः अवतारिका वर्तते अत्र पश्यन्तु ननु च वास्तवेन रूपेण पय आदेः प्राधान्यात् तस्यैव ईप्सिततमत्वं न्याय्यं न तु गवादेः उपसर्जनभूतक्रियापेक्षम् ईप्सिततमत्वं युज्यते प्रधानसन्निधाने गुणस्य ईप्साप्रकर्षविषयत्व अभावात् किं वदति गान्दोग्धिपयः इति गोपः गां पयः दोग्धि इति वाक्ये पयादयः पयस् इत्यादयः एतादृशानि वाक्यानि यानि सन्ति एतेषु वाक्येषु किं सन्ध्या किं पृच्छति पुनः एकवारं किं नावगतं वा किं नावगतं सन्ध्या किं नावगतं सन्ध्या पूर्वस्यां कारिकायां यदुक्तं तद् नावगतं वा अधुना यद् आरब्धं तत् पूर्वं यद् उक्तं तत्र अधिकः विषयः एव नास्ति निजन्तधातुः निजरहितधातुः किं वदति केचन धातवः निच् प्रत्ययं विनापि निच् सहितम् अर्थं बोधयन्ति निच् सहितः अर्थः नाम गमयति ज्ञापयति बोधयति पाठयति वादयति चालयति एवं ये निजन्ताः सन्ति प्रेरणार्थे निच् प्रत्ययसहिताः स्वार्थनिजन्ताः न चोरयति कथयति गणयति दुःखयति सुखयति एतेषु अपि तादृशः अर्थः अस्ति इति न चिन्तनीयं यतोहि एतेषु चोरयति एवं कथयति गणयति इत्यादिषु निच् प्रेरणार्थे न विहितः स्वार्थे विहितः अत्र प्रसङ्गः प्रेरणार्थकनिच् विषयस्य कश्चन प्रेरयति कंचन यथा छात्रः पाठं पठति अध्यापकः छात्रं पठितुं प्रेरयति तदा पाठयति इति भवति तस्मिन् सन्दर्भे किं भवति पठ इत्यस्य अर्थः पठनानुकूलव्यापारः पाठयति नाम पठनानुकूलव्यापारः तदनुकूलव्यापारः पठनानुकूलः व्यापारः चैत्रे अस्ति तदनुकूलव्यापारः अध्यापके अस्ति पठनानुकूलव्यापारनिरूपितकर्मत्वं ग्रन्थस्य वा पाठस्य वा भवति
पठनानुकूलव्यापारानुकूलव्यापारस्य फलं कः भवति छात्रः भवति अतः तत्रापि कर्मसंज्ञा प्राप्ता इति विषयः अवगतो वा एवं निजन्तस्थले कर्मद्वयं सिद्ध्यति उभयत्रापि कर्तुरीप्सिततमं कर्म इति सूत्रेणैव कर्मसंज्ञा सिद्ध्यति पाठस्यापि कर्मसंज्ञा छात्रस्यापि कर्मसंज्ञा कर्तुरीप्सिततमं कर्म इति सूत्रेणैव सिद्ध्यति तर्हि गतिबुद्धिप्रत्यवसानार्थ इति एकं सूत्रं वर्तते तेन सूत्रेण किं क्रियते कर्मसंज्ञा एव क्रियते कदा क्रियते निजन्तस्थले क्रियते निजन्तस्थले कदा गत्यर्थकाः बुद्ध्यर्थकाः भोजनार्थकाः शब्दकर्मकाः अकर्मकाः धातवः निजन्तत्वेन प्रयुज्यमानाः सन्ति चेत् तेषां निजरहिते प्रयोगे यः कर्ता तस्य कर्तुः निजन्ते कर्मसंज्ञा भवति इति यथा चैत्रः अथवा रामः वनं गच्छति दशरथः रामं वनं गमयति रामः वनं गच्छति इति प्रसंगे गच्छति इति निजरहितः तिङन्तप्रयोगः गत्यर्थकः गमधातुः तस्मिन् कर्ता वर्तते रामः तस्य रामस्य कर्मसंज्ञा भवति कदा एषः यदि गमधातुः निजन्तत्वेन नाम गमयति इति निजन्तत्वेन लटि प्रयुक्तश्चेत् रामस्य का संज्ञा भवति कर्मसंज्ञा भवति लटि प्रयुक्तश्चेत् नाम अत्र लटि प्रयुक्तः सर्वत्र लटि प्रयुक्ते एव कर्मसंज्ञा इति न चिन्तनीयम् एवम् अत्र गमयति इति निजन्त लट् प्रयोगः कृतः अतः गच्छति इत्यत्र यः कर्ता अस्ति रामः सः गमयति इति प्रयोगे कर्मसंज्ञकः भवति गतिबुद्धिप्रत्यवसानार्थ इति सूत्रेण वस्तुतः तत्र रामस्यापि कर्मसंज्ञा कर्तुरीप्सिततमं कर्म इति सूत्रेणैव सिद्धं गतिबुद्धिप्रत्यवसानार्थ इति सूत्रं कुतः आरब्धम् इति चेत् नियमार्थम् इति व्याख्यातारः निरूपयन्ति कः सः नियमः गत्यर्थकाः बुद्ध्यर्थकाः भोजनार्थकाः शब्दकर्मकाः अकर्मकाः धातवः यदि प्रयुक्ताः तर्हि एव निजरहिते यः कर्ता तस्य निजन्ते कर्मसंज्ञा भवति अन्ये धातवः यदि निजन्ताः प्रयुक्ताः तर्हि अपि तत्र निजरहिते कर्तुः निजन्तप्रयोगे कर्मसंज्ञा न सिद्ध्यति इति नियमः कश्चन तत्र सिद्धः इति एतावान् विषयः एकः अधुना प्रसङ्गः कः दुह् याच पच दण्ड इति केचन धातवः ते प्रयुक्ताश्चेत् अपादानादीनाम् अविवक्षायां तेषां कर्मसंज्ञा भवति इति अकथितं च इति सूत्रेण उक्तं यथा गां दोग्धि पयः बलिं याचते वसुधां मानवकं पन्थानं पृच्छति तण्डुलानोदनं पचति एतेषु उदाहरणेषु यं कमपि उदाहरणं स्वीकुर्मश्चेत् गां दोग्धि पयः इति स्वीकुर्मश्चेत् अत्र दुहधातुनिरूपितव्यापारजन्यफलाश्रयत्वं पयसि अस्ति इति कृत्वा पयसः कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञा दुहधातोः अर्थः यः व्यापारः तस्माद् व्यापारात् निष्पन्नं यत् फलं तत् फलं पयसि वर्तते इति कृत्वा किं भवति तस्य कर्मसंज्ञा अथवा कर्तुः दोहनक्रियया ईप्सिततमत्वात् पयसः कर्मसंज्ञा कर्तुरीप्सिततमं कर्म इति सूत्रेण भवति चेत् कर्मणि द्वितीया विभक्तिः अतः पयः इति द्वितीया विभक्तौ निष्पन्नं तत्र गवि विद्यमानस्य पयः पृथक् कृतत्वात् पृथक्करणे गोः अवधित्वम् अस्ति इति कृत्वा ध्रुवमपाये अपादानमिति सूत्रेण तस्य गोः अपादानसंज्ञा वस्तुतः वक्तव्या परन्तु तत्र गोः अपादानस्य अविवक्षायाम् अकथितं च इति सूत्रेण कर्मसंज्ञा कर्मणि द्वितीया विभक्तिः गां दोग्धि गां पयः दोग्धि इति वाक्यं निष्पन्नम् एवम् अस्मिन् प्रसङ्गे एव दुह इति यः धातुः एवं एकेपि धातवः 16 धातवः वा भवन्तु 12 धातवः भवन्तु एकेपि धातवः सन्ति तेषां प्रयोगे
अपादानादीनाम् अविवक्षायां कर्मसंज्ञा सिद्ध्यति इति यद्यद्वदन्ति अकथितं च इति सूत्रेण यन्निरूपितं वस्तुतः तन्नापेक्षते इति अत्र वाक्यपदीयकर्ता भर्तृहरिः अस्यां कारिकायां तद् निरूपयति किम् अकथितं च इति सूत्रमेव वस्तुतः नापेक्षते नास्ति चेत् गवादीनां कथं कर्मसंज्ञा सिद्ध्यति इति चेत् तत्रापि गवादीनामपि कर्तुरीप्सिततमं कर्म इति सूत्रेणैव कर्मसंज्ञा सिद्ध्यति इति बोधयति कथं तस्य कर्मसंज्ञा सिद्ध्यति इति चेत् तत्र दुह इत्यादयः ये धातवः सन्ति तेषां व्यापारद्वयम् अर्थः एकः व्यापारः अर्थः नास्ति व्यापारद्वयम् अर्थः व्यापारद्वयमस्ति चेत् फलद्वयं भवति इति कृत्वा एकं तु अतः फलाश्रयम् एकं पयः एकः गौः इति उभयोः कर्मसंज्ञा कर्तुरीप्सिततमं कर्म इति सूत्रेणैव सिद्ध्यति इति बोधयति निजन्तरहितेऽपि धातौ निचि यथा व्यापारद्वयमर्थः तथा व्यापारद्वयमर्थः अत्रापि भवति इति बोधयति अवगतं वा दुह इति धातोः केवलधातोः अर्थः निजन्ते यथा व्यापारद्वयमर्थः तथा निजरहिते केवल दुह धातौ अपि व्यापारद्वयमर्थः भवति इति बोधयति तेन कर्तुरीप्सिततमं कर्म इति सूत्रेणैव उभयत्र कर्मसंज्ञा सिद्धा अतः अकथितं च इति सूत्रं नापेक्षते इति बोधयति एवं चेत् पूर्वं गति बुद्धि प्रत्यवसानार्थकाः ये धातवः ते प्रयुक्ताश्चेदेव कर्मसंज्ञा इति कश्चन नियमः पठितः सः नियमः दुहादिविषये अपि प्रसक्तः स्यात् इति पुनः संशयः तर्हि समाधानं वदति सः नियमः यः पठितः सः केवलं निजन्ताः प्रयुक्ताश्चेत् गत्यर्थकाः बुद्ध्यर्थकाः इति निजरहिताः प्रयुक्ताश्चेत् तत्र अयं नियमः न प्रवर्तते दुहादिविषये निचं विना एव सः अर्थः बोधते अतः निजन्तः न सम्पन्नः तस्मात् सः नियमः अत्र न प्रवर्तते इति तस्याः कारिकायाः अभिप्रायः अधुना अवगतो वा अधुना अवगतः वा दुहादिधातूनां द्व्यर्थत्वं कथं सिद्ध्यति दुहादिधातूनां द्व्यर्थत्वं नाम उदाहरणं वदामि पच इति धातुः तत्र सम्यक् अवगन्तुं शक्नुवन्ति दुह इति ईषत् एतदपेक्षया जटिलमस्ति पच इति पश्यामः पच इति धातुः अपि दुहादिषु विद्यमानः पच धातोः अर्थः कः इति चेत् विक्लेदनं निर्वर्तनम् इति अर्थद्वयं विक्लेदनं निर्वर्तनं नाम किम् इति चेत् ओदनं पचति ओदनं पचति नाम ओदनं निष्पादयति निर्वर्तयति किं कृत्वा यत् पूर्वं तण्डुलरूपे विद्यमानं कठिनं द्रव्यमस्ति तत् मृदुत्वं सम्पाद्य तस्मात् ओदनरूपं पदार्थं निर्वर्तयति तण्डुलान् विक्लेदयन मतलब उसको नरम करते हुए ओदनं निष्पादयति ओदनं निर्वर्तयति इति केवलपचधातोः एव विक्लेदनम् इत्यपि अर्थः एवं निर्वर्तनम् इत्यपि अर्थः अर्थद्वयमस्ति इति कृत्वा विक्लेदनम् एकस्मिन् द्रव्ये भवति विक्लिप्तिः तण्डुले भवति निर्वर्तनम् ओदने भवति व्यापारद्वयं व्यापारद्वयान् निष्पन्नं फलद्वयं फलमपि उभयत्र वर्तते इति कृत्वा तयोः उभयोः अपि कर्मसंज्ञा इति भाष्ये प्रतिपादितः अयम् अंशः अधुना अवगतो वा
हा सर्वेपि एतान् सर्वान् विषयान् अवगतवन्तः? कश्चन क्लेशः तु नानुभूतः अथवा अस्पष्टता? शेखर कश्चन प्रश्नः अध्यापकः छात्राणां एकनिमिषं प्रश्नः कः? छात्राय पाठं पाठयति न तत्र विवक्षा अपरा अस्ति छात्राय पाठं पाठयति नाम सः विषयः कः इति चेत् भेदविवक्षा अभेदविवक्षा तत्र छात्रस्य उद्देश्यत्वम् अस्ति छात्राय पाठं पाठयति इति प्रसंगे वस्तुतः निजन्तप्रयोगे तत्र अवबोधनार्थकः धातुः प्रयुक्तः इति कृत्वा कर्मसंज्ञा भवेत् परन्तु एतादृशः प्रयोगः यदि प्रयुक्तः तर्हि तत्र किम् अवगन्तव्यं नाम छात्रमुद्दिश्य पाठं पाठयति तत्र सः अवगच्छेदिति कृत्वा छात्रस्य उद्देश्यत्वेन विवक्षा अवगतं वा एतान् विषयान् अपि वयम् अग्रे पठिष्यामः अस्मिन्नेव वाक्यपदीये एव वयं पठिष्यामः अग्रे तत्र इतोपि स्पष्टता भविष्यति अस्तु अस्तु तर्हि सम्प्रति अन्या कारिकाया अस्ति तां पश्यामः तत्र आदौ अवतरणिका अस्ति तत्र विषयः कः उक्तः इति चेत् पय आदेः प्राधान्यात् तस्यैव ईप्सितमत्वम् गाम्दोग्धिपयः बलिं याचते वसुधाम् इत्यत्र एतेषां प्रधानत्वं वर्तते पयस् इत्यादीनाम् अतः तस्य ईप्सितमत्वम् अस्ति इति कृत्वा तस्यैव कर्मसंज्ञा गवादीनां तु न भवति इति अत्र प्रश्नः अथवा पूर्वपक्षम् उपस्थापयति प्रधानसन्निधाने गुणस्य ईप्सा प्रकर्षविषयत्वाभावात् कुतः एवम् इति वदति चेत् दोग्धि अथवा पचति एवं धातवः प्रयुक्ताश्चेत् तत्र ईप्सिततमत्वं पयसि अस्ति ओदने अस्ति ग्रामे अस्ति अतः तेषाम् ईप्सिततमत्वात् कर्मसंज्ञा भवति ईप्सितप्रकर्षः प्रकर्षणम अतिशयः एकस्मिन् वस्तूनि सम्भवति इति कृत्वा तस्यैव कर्मसंज्ञा भवितुमर्हति गवादीनां तु ईप्सिततमत्वं न सिद्ध्यति तर्हि कथं तेषां कर्मत्वम् इति प्रश्नः विषयः अवगतः खलु न च कारकप्रकरणे इति एवम् आशंका कृता तस्य समाधानत्वेन ईषत् वदति अत्र न च कारकप्रकरणे साधकतमं करणम् इति तमग्रहणात् प्रकर्षः न विवक्ष्यते इति शक्यते तत्र वक्तुम् ईप्सिततमम् इति साक्षात् प्रकर्षविवक्षार्थं तमप् श्रुतेः उपादानात् लिङ्गस्य तु अन्यत्र कृतार्थत्वात् गङ्गायां घोषः इत्यादौ अधिकरणसंज्ञा यथा स्यात् इति अत्र कश्चन सिद्धान्तः अस्ति एषः सिद्धान्तः साधकतमं करणम् इति सूत्रे कौमुद्यामपि आगमिष्यति कः सः सिद्धान्तः इति चेत् कारकप्रकरणे प्रकर्षः न विवक्ष्यते प्रकर्षः न विवक्ष्यते नाम तमपग्रहणात् प्रकर्षः नाम अतिशयार्थः न विवक्ष्यते इति कश्चन सिद्धान्तः तेन सिद्धान्तेन ईप्सिततमम् इत्यत्रापि प्रकर्षस्य आश्रयः न स्यात् इति चेत् तत्र समाधानं वदति प्रकर्षस्य आश्रयः न स्यात् इत्यस्य फलम् अन्यत्र निरूपितम्
अतः ईप्सिततमम् इत्यत्र साक्षात् तमपु प्रत्ययविधानात् प्रकर्षत्वम् आश्रीयते एव इति बोधय। प्रकर्षः नाम उत्कृष्टत्वम् अतिशयत्वम् इति अर्थः। ईप्सिततमं नाम ईप्सितम् इति न, ईप्सिततमम् अत्यन्तं यदिष्टं तस्य कर्मसंज्ञा इति खलु सिद्धम्। किं वदति अत्र? साधकतमं करणम् इति सूत्रे तमपग्रहणस्य प्रयोजनत्वेन कश्चन सिद्धान्तः उक्तः। कः सः सिद्धान्तः? कारकप्रकरणे गौणमुख्यन्यायः न प्रवर्तते इति एकः। गौणमुख्यन्यायः नाम मुख्यस्यैव मुख्यं यद्वर्तते क्रियायां करणत्वेन वा सम्प्रदानत्वेन वा अधिकरणत्वेन वा यत्किञ्चित् मुख्यमस्ति तस्यैव सा संज्ञा भवति इति न, अप्रधानं यद्वर्तते तस्यापि सा संज्ञा भवति इति तत्र सिद्धान्तः कश्चन प्रतिपादितः। प्रकर्षस्य आश्रयणं न भवति इत्यपि प्रतिपादितः। तेन किं सिद्धमिति चेत् आधारोऽधिकरणम् इति सूत्रेण या अधिकरणसंज्ञा विधीयते सा अधिकरणसंज्ञा यत्र प्रधान आधारः नास्ति अथवा आधारत्वेन आधारस्य वस्तुतः यल्लक्षणं तत् लक्षणं सम्पूर्णतया न प्रवर्तते चेदपि तस्य अधिकरणसंज्ञा भवति इति बोधयति। सः प्रसङ्गः आगतश्चेत् वक्तव्यः एव भवति, तदा एव अवगन्तुं शक्नुवन्ति। कः विषयः नाम अत्र आधारोऽधिकरणम् इति एकं सूत्रं, तेन अधिकरणमिति संज्ञा विधीयते। इदं सर्वम् अग्रे आगमिष्यति। अत्रापि प्रसङ्गः आगतः इति सकृद्विचार्य अग्रे गच्छामः। आधारः नाम कः इति चेत् सः आधारः त्रिविधः इति अनन्तरं प्रतिपाद्यते। ततः अपि प्राक् कर्तुः यः सम्पूर्णतया आधारत्वेन भवति तस्य अधिकरणसंज्ञा भवति। सम्पूर्णतया आधारत्वेन नाम कर्तुः व्यापकत्वं तस्मिन् द्रव्ये सम्पूर्णतया स्यात्, अभिव्यापकत्वम् इति वदन्ति। तादृशस्य आधारस्य अधिकरणम् इति नामधेयं भवति इति अर्थः वस्तुतः तत्र सिद्धः आधारोऽधिकरणम् इति सूत्रे। परन्तु सः एव अर्थः आश्रीयते चेत् यत्र कर्तुः वा कर्मणः वा सम्पूर्णः आधारः नास्ति, ईषदाधारः वर्तते, तादृशेषु प्रसङ्गेषु अधिकरणसंज्ञा न सिद्ध्यति। अथवा तत् समीपवर्ती आधारत्वं, गङ्गायां घोषः इति उदाहरणं वदन्ति। गङ्गायां घोषः नाम अत्र गङ्गा इत्यस्य गङ्गाप्रवाहः इति नास्ति अर्थः, गङ्गा नदी नास्ति अर्थः। कः अर्थः? गङ्गा नाम गङ्गातीरम् इति अर्थः। गङ्गातीरे घोषः इति गङ्गायां घोषः इति वाक्यस्य अर्थं बोधयन्ति। एतस्य विचारः आर्थिकग्रन्थेषु महान् वर्तते। अत्र केवलम् अधिकरणस्य प्रसङ्गः एव विचार्यते। गङ्गायां घोषः नाम गङ्गातीरे घोषः। गङ्गातीरार्थबोधकः अत्र गङ्गाशब्दः। तत्र घोषः नाम कश्चन ग्रामविशेषः, ग्रामः। गङ्गायां घोषः इत्यत्र ग्रामस्य सम्पूर्णं व्यापकत्वं नास्ति, गङ्गा समीपव्यापकत्वं। गङ्गायाः समीपे यः तीरः तत्र सः आधारभूतः वर्तते ग्रामस्य। यदि आधारः नाम अभिव्यापक आधारः एव सर्वदा स्वीक्रियते तर्हि गङ्गा इति अभिव्यापकाधारः नास्ति, औपश्लेषिकः आधारः इति कृत्वा तत्र अधिकरणसंज्ञा न सिद्ध्येत। परन्तु तथा प्रयोगः लोके दृश्यते। अतः कारकप्रकरणे मुख्ये एव ताः संज्ञाः कर्तृकर्मादयः संज्ञाः भवन्ति इति न,
गौणे अपि अप्रधाने अपि ताः संज्ञाः भवन्ति। अतः प्रधानम् अधिकरणं नाम सम्पूर्णव्यापकत्वं यद्वर्तते तत् प्रधानं भवतु नाम, परन्तु सम्पूर्णम् आधारत्वेन नास्ति चेदपि तस्य अधिकरणसंज्ञा भवत्येव। अतः गङ्गायां घोषः इति सिद्ध्यति इति निष्पन्नम् इति तस्य सिद्धान्तस्य प्रयोजनं दर्शयति। अतः साधकतमं करणम् इत्यत्र तमग्रहणं कृतम्। एतेन किं सिद्ध्यति? अन्यानि वस्तूनि अन्यान्यानि वर्तन्ते क्रियासाधकानि, तेषां सर्वेषां यद्यपि करणत्वं सिद्ध्यति, परन्तु तेषु साधनेषु अत्यन्तं यद्वर्तते तस्यैव करणसंज्ञा इति वक्तुं तमग्रहणं कृतम्। मुख्यस्यैव करणसंज्ञा गौणस्य करणसंज्ञा न भवति इति वक्तुं तमग्रहणं कृतम् इति तत्र तमग्रहणस्य प्रयोजनं तेषु प्रसङ्गेषु निरूपयन्ति। एवम् ईप्सिततमम् इत्यत्रापि प्रकर्षविवक्षा अस्ति इति कृत्वा यद् अत्यन्तम् इष्टं वर्तते तस्यैव कर्मसंज्ञा, अन्यस्य न भवति। अतः प्रधानं यद्वर्तते अत्र पयः तस्यैव कर्मसंज्ञा भवति, गवादीनां तु कर्मसंज्ञा एव कर्तुरीप्सिततमं कर्म इति सूत्रेण न भवति इति बोधयति। तर्हि यः सिद्धान्तः कश्चन आगतः साधकतमं करणम् इति सूत्रे, सः सिद्धान्तः कुत्र प्रयोजनं लभते इति चेत् गङ्गायां घोषः इत्यादिषु प्रसङ्गेषु तस्य प्रयोजनं भवति। तमपं विहाय यत्र यत्र संज्ञा निर्दिष्टा तत्र तत्र तस्याः उपयोगः भवति, तस्य सिद्धान्तस्य उपयोगः भवति इति अस्यां पंक्तौ प्रतिपादितम्। लिङ्गस्य तु, लिङ्गस्य नाम चिह्नस्य, किं चिह्नं? गौणमुख्यपरिभाषा न प्रवर्तते इति वा? मुख्यस्यैव सा संज्ञा न, अपि तु अमुख्यस्यापि सा संज्ञा भवति इति यः सिद्धान्तः कारकप्रकरणे प्रतिपादितः, सः सिद्धान्तः तस्य अत्र लिङ्ग इति व्यवहारः। लिङ्गं नाम चिह्नम् इति अर्थः, ज्ञापकम् इति अर्थः। तस्य ज्ञापकस्य कुत्र प्रयोजनं? गङ्गायां घोषः इत्यादिषु अधिकरणसंज्ञाविशिष्टेषु स्थलेषु प्रयोजनं वर्तते। अतः ईप्सिततमम् इत्यत्र तमप् इति प्रत्ययग्रहणात् प्रकर्षस्य विवक्षा अस्त्येव इति बोधयति। श्रुत्या हि लिङ्गबाधा श्रुतिलिङ्गवाक्यप्रकरणस्थानसमाख्यानां पूर्वं पूर्वं बलीयः अर्थविप्रकर्षात् इति न्यायविद्भिः उक्तत्वात् कथं गवादेः पूर्वेण कर्मसंज्ञा इत्याशङ्क्याः। किं वदति? अत्र विषयस्तु एषः एव, गवादेः पूर्वेण कर्मसंज्ञा कथम् इति आशङ्क्याः। कथं? गवादेः नाम अप्रधानभूतानां कथं कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञा सिद्ध्यति, यतोहि प्रधानस्यैव तत्र कर्मसंज्ञा इति। ईप्सिततमम् इति तमप् श्रुत्या लिङ्गस्य बाधा भवति। श्रुत्या हि लिङ्गबाधा इति वर्तते खलु वचनं, तस्य कः अर्थः? अत्र श्रुतिः नाम साक्षात् श्रूयते, किं? तमप् इति प्रत्ययः श्रूयते। लिङ्गं, किं लिङ्गं? चिह्नं, ज्ञापकं वर्तते। किं तद् ज्ञापकं? कारकप्रकरणे मुख्यस्यैव ग्रहणम् इति न, गौणस्यापि ग्रहणं भवति। अतः प्रधानस्यापि कर्मसंज्ञा अप्रधानस्यापि कर्मसंज्ञा इति ज्ञापकेन सिद्धम्। श्रुत्या नाम तमप् इति श्रुत्या किं सिद्धं? प्रकर्षस्यैव कर्मसंज्ञा, अत्यन्तम् ईप्सितं यद्वर्तते तस्यैव कर्मसंज्ञा इति तमप् ग्रहणेन सिद्धम्। उभयोः मध्ये कस्य बलवत्वं वर्तते इति चेत् अत्र मीमांसासूत्रं दर्शयति। श्रुतिलिङ्गवाक्यप्रकरणस्थानसमाख्यानां
पूर्वं पूर्वं बलीयः अर्थविप्रकर्षात्। यथा व्याकरणे पूर्वपर नित्य अन्तरङ्ग अपवादानाम् उत्तरोत्तरं बलीयः इति सिद्धान्तः परिभाषा काचित् वर्तते, तथा मीमांसासु शास्त्रे इदमेकं वर्तते सूत्रं। किं तत् सूत्रं? श्रुति लिंग वाक्य प्रकरण स्थान एतेषु पूर्वं पूर्वं बलीयं भवति। श्रुति लिंग उभयोः एकस्मिन्नेव प्रसंगे प्रवृत्तिः दृश्यते। एकत्रैव श्रुतिः अपि अस्ति, लिङ्गेनापि किञ्चित् उच्यते। कस्य बलवत्वं स्वीकार्यम् इति चेत् पूर्वं पूर्वं बलवत्वं। पूर्वं श्रुतिलिङ्गयोः पूर्वं किं वर्तते? श्रुतिः। अतः यत्र श्रुतिलिङ्गयोः श्रुतिलिङ्गयोः मध्ये स्पर्धा, तर्हि श्रुतेः एव प्राबल्यम्। किमर्थं? तस्य पूर्वं विद्यमानत्वात् अस्मिन् सूत्रे। अतः अत्र श्रुतिलिङ्गयोः उभयोः अपि प्रवृत्तिर्वर्तते। ईप्सिततमम् इति श्रुतिः तमप् लिङ्गं वर्तते। कारकप्रकरणे केवलं प्रकर्षस्यैव ग्रहणम् इति ज्ञापकेन सिद्धम्। उभयोर्मध्ये कस्य बलवत्वम् इति चेत् श्रवणात्, साक्षात् श्रवणात् श्रुतेः बलवत्वम्। अतः ईप्सिततमम् इत्यत्र प्रकर्षाश्रयणं क्रियते इति विषयस्यैव बलवत्वं भवति। तेन नाम ईप्सिततम कर्तुरीप्सिततमं कर्म इति सूत्रे प्रकर्षाश्रयणेन पयसः एव कर्मसंज्ञा सिद्धा, न तु गोः। अतः कथं तर्हि कर्तुरीप्सिततमं कर्म इति सूत्रेणैव गोः कर्मसंज्ञा सिद्ध्यति इति कथं पूर्वस्यां कारिकायां निरूपयति इति शङ्का। तस्य समाधानमधुना अस्यां कारिकायां बोधयति। करणस्य स्वकक्षायां न प्रकर्षाश्रयो यथा कर्मणोऽपि स्वकक्षायां न स्यात् अतिशयस्तथा इति। इतः आरभ्य पुनः श्वः पठिष्यामः वयम्।